ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಆತ್ಮೀಯರೇ ಇಂದು ನಾವು ಕಾರ್ತಿಕ ದಾಮೋದರ ಸ್ತೋತ್ರದ ಬಗ್ಗೆ ತಿಳಿಯೋಣ ಈ ಕಾರ್ತಿಕ ಮಾಸದಲ್ಲಿ ಈ ಸ್ತೋತ್ರವನ್ನು ಶ್ರೀಕೃಷ್ಣ ಪರಮಾತ್ಮನಿಗೋಸ್ಕರ ಪ್ರಾತಃ ಕಾಲ ಹಾಗೂ ಸಂಧ್ಯಾಕಾಲದ ಸಮಯ ಜ್ಯೋತಿಯನ್ನು ಬೆಳಗುವ ವೇಳೆ ಪಠಿಸಬೇಕು ಈ ಸ್ತೋತ್ರದಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಪರಮಾತ್ಮನ ದಶಾವತಾರದ ಬಗ್ಗೆ ವಿವರಿಸಲಾಗಿದೆ ಅಸ್ತೋತ್ರವನ್ನು ಹೇಳೋಣ ಮತ್ಸ್ಯಾಕೃತಿಧರ ಜಯ ದೇವೇಶ ವೇದ ವಿಬೋಧಕ ಕೂರ್ಮಸ್ವರೂಪ ಮಂದರ ಗಿರಿಧರ ಸೂಕರ ರೂಪ ವಿಧಾರಕ ಜಯ ದೇವೇಶ ಕಾಂಚನ ಲೋಚನ ನರ ದುಷ್ಟ ಹಿರಣ್ಯಕ ಭಂಜನ ಜಯ ಭೋ जय जय वामन बलिविध्वंसिन् दुष्टकुलान्तकभार्गवरूपा जय विश्ववसा सुतविध्वंसिन् जय कंसारे यदुकुलतिलक जय वृन्दावनचर देवेशा नन्दकुमार जय गोवर्धनधरवत्सारे धेनुकभञ्जन जय कंसारे रुक्मिणीनायक जय गोविन्द सत्यावल्लभ खगवर जय खगवरवाहन जय मुरभञ्जन पार्थसखे त्वं भौमविनाशकदुर्जन हारिन् सज्जनपालक जय देवेश शुभगुणगणपूरितविश्वेश जयपुरुषोत्तमनित्यविबोध भूमिभरान्तककारणरूपा का जयखरभञ्जनदेववरेण्य विधिभवमुखसुरसतसुवन्दितसच्चरणाम्बुजकञ्जसुनेत्र सकलसुरासुरनिग्रहकारिन्पूतनिमारणजयदेवेश यद्भ्रमविभ्रममात्रा तदितम् आकमलासन शम्भुविपाद्यम् सृष्टिस्थितिलयं रुच्छति सर्वं स्थिरचरवल्लभसत्वं जय भो जय जयगोपीकुचकुङ्कुमाङ्किताङ्गा पाञ्चाली परिपालनजय भो जयगोपीजनरञ्जनजय भो जयरासोत्सववरतलक्ष्मीशा सततसुखाणवजय कञ्जाक्ष जय जननीकरपाशसुबद्धा हरणान्नवनीतस्य सुरेश बालक्रीडानपरजय भो त्वं मुनिवरवन्दितपादपद्मेश कालीयाफणिफणमर्दन जय भो द्विजपत्न्यर्पितमस्विभोन्नम् श्रीराम्बुदीकृतनिलयनदेवा वरदमहाबलजय जयकान्ता दुर्जनमोहनबुद्धस्वरूपा वरद जय दुर्जन महाबल जय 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 भो जय विश्वात्मन् कुर्या पठेन्नव कुर्यान्निराजनम्बुध घटिकद्वयाशिष्टायां स्नानं विधिः अन्यथा नरकं याति यावदिन्द्राश्चतुर्दश इति कार्तिकदामोदरस्तोत्रं सम्पूर्णम् इति श्रीपञ्चरात्रगमे हंसब्रह्मसंवादे श्रीकार्तिकदामोदरस्तोत्रं सम्पूर्णम्